ದೀಪಾವಳಿಯ ಶುಭಾಶಯಗಳು ಇವತ್ತು ದೀಪಾವಳಿಯ ಮೂರನೆಯ ದಿನವಾಗಿರುವುದರಿಂದ ಇವತ್ತು ಬಲೀಂದ್ರನ ಹಾಗೂ ಗೋವರ್ಧನ ಪೂಜೆ ಮಾಡಲಾಗುತ್ತದೆ ಇವತ್ತು ಬಲೀಂದ್ರನ ಈ ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಕೇಳಿದರೆ ನಮ್ಮ ನಿಮ್ಮೆಲ್ಲರ ಜೀವನದಲ್ಲಿ ಅಂದುಕೊಂಡದ್ದೆಲ್ಲ ಈಡೇರಲಿದ್ದು ಜೀವನದಲ್ಲಿ ಸುಖ ಶಾಂತಿ ನೆಮ್ಮದಿ ಆರೋಗ್ಯ ಐಶ್ವರ್ಯ ಇರಲಿದೆ वन् हु निमिष बलीन्द्रन ई शक्तिशाली मन्त्रवन केलोण बतुं विरोचन सुतप्रभु भविष्येन्द्र सुरते विष्णुसान्निध्यतो भवा गोवर्धनाधराधरा गोकुलतृणकारका विष्णुबाहुवृत्युच्छाया गावं कोटिप्रभो भव ॐ नमो वासुदेवाय नमः बलिराजा नमस्तुव्यं विरोचनसुतप्रभु भविष्येन्द्रसुरा गोवर्धनधराधरा गोकुलतृणकारका विष्णुमाकृत्युच्छाया गावं कोटिप्रभु भव ॐ नमो वासुदेवाय नमः बलिराजानमस्तुभ्यं विरोचनसुतप्रभो भविष्येन्द्रसुरा गोवर्धन विष्णुसानिध्यदो भवा विष्णु बाहु विष्णुवा गावं कोटि प्रभो भववा ओम नमो वासुदेवाय नमः बलिराजानमस्तुव्यं विरोचनसुतः प्रभो भविष्येन्द्रः सुरारते विष्णुसानित्यदो भवा गोवर्धनधराधरा गोकुलतृणकारका राजा नमस्तव्यं विरोचनसुतप्रभु भविष्येत्र सुरारते विष्णुसानित्यद्रुभवा गोवर्धनधराधरा गोकुलतृणकारका विष्णुबाहोकृत्युच्छाया गाव कोटि ो वासुदेवाय नमः बलिराचानमस्तुभ्यं विलोचनसुतः प्रभु भविष्येन्द्रः सुनारते विष्णुसान्निध्यदो भवा गोवर्धनधराधरा गोकुलतृणकारका विष्णुवा कोटि भो भव ॐ नमो वासुदेवाय नमः बलिराजमानमस्तुभ्यं विरोचन प्रभु भविष्येन्द्र सुराणते भव भवा ृणकारका विष्णुबाहु कृत्युच्छाय गापं कोटिप्रभो भव नमो वासुदेवाय नमः बहिराजा नमस्तोभ्यं विरोचनसुतप्रभु भविष्येन्द्रस् गोवर्धनधराधरा गोकुलत्रणकारका विष्णुमाहो कृतच्छाया गां कोटिप्रभो भव नमो वासुदेवाय नमः गोवर्धनधराधरा गोकुलतृणकारका विष्णुबाहो मृत्युच्छाया गाम कोटिप्रभो भव ॐ नमो वासुदेवाय नमः बलिराजानमस्तुभ्यं विरोचन सुतप्रभु भविष्येन्द्र गोवर्धनाधराधरा गोलत्रणकारका विष्णुवाकृतिक्षाया दोङ्गोटिप्रभो भवा ॐ नमो वासुदेवाय नमः बैराजानमस्तव्यं विरोचनसुतप्र भविष्येन्द्र सुरारते विष्णुसानित्यदो भव गोवर्धनधराधरा गोकुलतृणकारका विष्णुबाहु कृत्युच्छाया बलिराजानमस्तुभ्यं विरोचन सुतप्रभो भविष्येन्द्रसुरारते सुरारते गोवर्धनदरादरा गोवर्धनधरादरा गोकुलत्रणकारका विष्णुबाहु सुदेवाय नमः बलिराजानमस्तुव्यं विरोचनस्तुतप्रभु भविष्येन्द्रः सुरारते गोवर्धनधरादरा गोकुलत्रणकार विष्णुबाहु प्रभु भवा ॐ नमो वासुदेवाय नमः बलिराजानमस्तुव्यं विरोचन सुतप्रभु भविष्येन्द्रस्तु विष्णुसानित्यदोभोहर्धनधरादरा गो गोकुलत्रणक विष्णुवा पृथुचाया गावं कोटिप्रभो ॐ नमो वासुदेवाय नमः बलिराजानमस्तुम्यं विरोचनसुतप्रभु भविष्येन्द्रसुरारते विष्णुसान्नित्यदो भव गोवर्धनधराधरा गोकुलत्रणकारका विष्णुवाहो कृत्युच्चाया गौ कोटिप्रभुपवा ॐ नमो वासुदेवाय नमः बलिराजा विरोचन विरोचनसुतप्रभु भविष्येन्द्रसुरारते विष्णुसान्निध्यदोभवा गोवर्धनधराधरा गोकुलतृणकारका विष्णुबाहु कृतुच्छाया गावं कोटिप्रभुभवा ॐ नमो वासुदेवाय नमः बलिराजानमस्तव्यम् विरोचनसुतप्रभु भविष्येन्द्रः सुरारते विष्णुसान्नित्यदो भवा गोवर्धनधराधरा गोकुलतृणकारका विष्णुवाहोकैतो गावं कोटिप्रभो भव ॐ नमो वासुदेवाय नमः ಮಂತ್ರ ಹೀಗಿರುತ್ತೆ ಮಂತ್ರದ ಅರ್ಥ ಬಂದು ಬಲಿರಾಜ ನಮಸ್ತೆ ನಿನಗೆ ನಮ್ಮ ಪೂಜೆಯನ್ನು ಸ್ವೀಕರಿಸು ವಿರೋಚನ ಸುತ ಅಂದರೆ ಬಲೀಂದ್ರನು ವಿರೋಚನನ ಮಗನಾಗಿರ್ತಾನೆ ಇದರ ಅರ್ಥ ಈ ರೀತಿ ಇರುತ್ತೆ ಹಾಗೆ ವಿಷ್ಣುದೇವರ ಅನುಗ್ರಹವು ಈ ಮಂತ್ರ ಕೇಳೋದರಿಂದ ವಿಷ್ಣುದೇವರ ಅನುಗ್ರಹವು ಸಿಗುತ್ತದೆ